कुटुम्बकलापे मम कुटुम्बम् एकं क्रीडां प्रदर्शयति। क्रीडायाः नाम पुराणपात्रान्वेषणम्। क्रीडायाः नियमाः मम माता वदति। पुराणपात्रान्वेषणम्। त्रयी मनसि एकं पात्रं चिन्तयति, रामायणतः वा महाभारततः वा भागवततः वा। आवां प्रश्नं पृष्ट्वा तत्किं पात्रम् इति ज्ञातुं प्रयत्नं कुर्वः, किन्तु सा प्रश्नस्य आम् न इत्येव उत्तरं ददाति, अन्यत् किमपि न वदति। अत्र निर्णायकौ पितामहौ। आरम्भं कुर्मः वा? सिद्धा वा? चिन्तितवती वा? आरम्भं कुर्मः। तत् पात्रं रामायणे वा? आम्। मनुष्यः वा? न। देवः? न। वानरः? न। राक्षसः? आम्। रावणः? न। कुम्भकर्णः? न। सः युद्धे मारितः वा? न। विभीषणः? न। राक्षसी वा? आम्। लंकिनी? न। शूर्पणखः? न। उत्तम वा? आम्। मंदोदरी? आम्। जय श्री राम। जय श्री राम। अधुना पितामहः एकं पात्रं चिन्तयति, वयं सर्वे मिलित्वा तत् किं पात्रम् इति प्रश्नं पृष्ट्वा ऊहितुं प्रयत्नं कुर्मः। पितामहः सिद्धः वा? आम्। अस्तु। तत् पात्रं रामायणे वा? न। महाभारते वा? न। भागवते वा? आम्। मनुष्यः वा? आम्। उत्तमः वा? न। सः कृष्णेन मारितः वा? आम्। कंसः? न। शिशुपालः वा? न। सः मथुरानगरवासी वा? आम्। चारुहः? उत्तमम्। वसुदेव सुतं देवं कंस चारुरमर्दनम् देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम्। धन्यवाद।